अथ सूर्य सूक्तम् चित्रं देवानामुदगादनेकं चक्षुरेर्मित्रस्य वरुणस्याग्नेः आप्राद्यावा पृथिवी अन्तरिक्षं सूर्य आत्म जगदस्तस्थुषश्च सूर्यो देवी मुषसं रोचमानां मर्यो नयोषामभ्येदि पश्चात् यत्र नरो देवयन्तो युगानि वितन्वते प्रतिभद्राय भद्रम् भद्रा अश्वा हरितः सूर्यस्य चित्र एतद्वा अनुमाद्यासा नमस्यन्तो दिवा पृष्ठमस्तु परिद्यावा पृथिवीयन्ति सद्यः तत्सूर्यस्य देवत्वं तन्महित्वं मध्याकर्तोर्विदरं सञ्जवार यदेदयुक्तहरितः सदस्तादाद्रात्रीवासस्तनुते सिमस्मै तन्मित्रस्य वरुणस्याभिचक्षे सूर्यो रूपं कृणुते द्यौरुपस्थे अनन्तमन्यदृषदस्य वाजः कृष्णमन्यद्धरितः संभरन्ति अद्य देवा उदिता सूर्यस्य निरम्मसपिपिता निरवद्यात् तन्नो मित्रो वरुणो मामन्तामदिति सिन्धुपृथिवी उदद्यौः इति सूर्यसूक्तम्।